अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः काश्यपान्वय संजातं नारायणपदाश्रितं श्रीमन्नारायणं वन्दे यतीश्वरश्रियादुषं वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। అత్యంత పవిత్ర మాసమైనటువంటి ఈ శ్రావణ మాసంలో కలియుగ ప్రత్యక్ష దైవం అఖిలాండకోటి బ్రహ్మాండ నాయకుడు శ్రీ శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామి యొక్క అనుగ్రహము భక్తులందరికీ ఉండి లోక కళ్యాణం జరగాలని సత్సంకల్పంతో ఈ స్వామివారి సన్నిధానంలో శ్రావణ మాసం యొక్క ఫలాలు అందరికీ దక్కాలి అనేటువంటి ఉద్దేశ్యముతో నిత్య అర్చన అనేటువంటి కైంకర్యం ప్రారంభం చేయడం జరిగింది. అందులో ఆసక్తి గల భక్తులు వారి యొక్క గోత్రనామాలు పంపించడం జరిగింది. ప్రతిరోజు కూడా వారి యొక్క గోత్రనామాలతో శ్రీవారికి అర్చన కైంకర్యం సమర్పించడం జరుగుతుంది. జై శ్రీమన్ వాసిష్ఠ మహర్షి గోత్రోద్భవస్య కృష్ణ లక్ష్మీ శ్రీనివాస శ్వేతానామ్యః సీతాంచంద్ర శ్రీశస్తానాం దేశకుటుంబానాం సుగంధవానాం ఏవం ముసనగర గోత్రోద్భవస్య సుధాకర లక్ష్మీ नरेश कुमार दीपा श्रुतिका शिवाक्षनामधेयस्य सकुटुम्बानाम् एवं विपरिषट् गोत्रोद्भवस्याः गुल्लम्बल्य मधुसूदन संध्या विनय सुप्रजा कौशिक आश्रित निर्वी सकुटुम्बानाम् एवं पस्मिट गोत्रोद्भवस्याः वादम राम कृष्णामधेयस्य धर्मपत्नी सरिता नाम्याः शिवानी कार्तिकेय सकुटुम्बानाम् एवं वृषभार गोत्रोद्भवस्याः जम्बाल विठ्ठल नामधेयस्य बालमणि श्रीनुगंगा सकुटुम्बानाम् एवं कौंडिल्य गोत्रोद्भवस्य मंजुला अलेगौड़ विजयगौड़ सकुटुम्बानाम् एवं भृगु महर्षि गोत्रोद्भवस्य ताड़िकावंशोद्भवस्य नरसय्य शंकर लक्ष्मी स्नेहित नैनिका सकुटुम्बानाम् एवं पस्मति गोत्रोद्भवस्य तेलांदे नामधेयस्य लक्ष्मी सकुटुम्बानाम् एवं मिथुनगर गोत्रोद्भवस्य पिपरी गंगाधर पुष्पलता प्रमोद स्वप्ना वैष्णवी रियांश सकुटुम्बानाम् एवं पस्मगोत्रोद्भवस्याः कुम्भ संदीप कुमार नामधेयस्य तेजस्विनी शिवांश सूर्यांश नामधेयस्य सकुटुम्बानाम् एवं पस्मगोत्रोद्भवस्य दुबासी भूपाल ममता सहना सहस्रा सकुटुम्बानाम् एवं पस्मगोत्रोद्भवस्याः गांडवंशोद्भवस्याः सुरेंद्र अनुराधा सुहास गगना वेंकम्मा सकुटुम्बानाम् एवं भरद्वाज गोत्रोद्भवस्य अमरेशं प्रसाद शर्मणामधेयस्य धर्मपत्नी पावनी नाम्नी सोमदत्त नारायण शर्मणामधेयस्य वन्दी रसज्ञा भाग्यलक्ष्मी सकुटुम्बानाम् एवं पस्मरि गोत्रोद्भवस्य कासर्ल देवराज नामधेयस्य लताला कार्तिकेय श्रीकरण राजवा सकुटुम्बानाम् एवं पालकाय गोत्रोद्भवस्य मंसाल यादव श्रीनिवास राधा राजू रंजन रोहित सकुटुम्बानाम् एवं वृषभार गोत्रोद्भवस्य जुन्नाल राजेश अनिता आशीष लक्ष्मी सकुटुम्बानाम् एवं संगिरा रामस्वामी लक्ष्मी राजेंद्र नवनीता राजेश सकुटुम्बानाम् एवं पस्पुनि गोत्रोद्भवस्य कासर्ल वेंकट स्वामी विजया निहारिका रोहित सकुटुम्बानाम् एवं बालकाय गोत्रोद्भवस्य मंसाल लक्ष्मव्वा बालराजव्वा तिरुपति लक्ष्मी सृंजित श्रीनाथ सकुटुम्बानाम् एवं बालकाय गोत्रोद्भवस्य मंसाल वेंकटराजु लावण्य श्रीध्विला श्रीकर नामधेयस्य सकुटुम्बानाम् एवं विश्वाल गोत्रोद्भवस्य देवशेखर लास्य उज्ज्वल देव आराध्य लक्ष्मी सकुटुम्बानाम् एवं गृहर्ष गोत्रोद्भवस्य ताड़िपावल किशन पद्मा लोकेश पावनी नागमणि सकुटुम्बानाम् एवं पस्मरि गोत्रोद्भवस्य कासर श्रीनिवास राणी सायन्ना सिद्धव्वा राघव शिवा सकुटुम्बानाम् एवं लोहित गोत्रोद्भवस्य गंगराजुल एकामृत शर्मा नामधेयस्य निखिला सप्तशृंगी सकुटुम्बानाम् एवं गृहर्ष गोत्रोद्भवस्य ताड़िमामला अनुसूया मोहन लावण्य संजीत प्रतिका सकुटुम्बानाम् एवं मुद्राल गोत्रोद्भवस्य भंडारी राम रेड्डी पुष्पलता सुरेंद्र रेड्डी श्वेता सद्विजय रेड्डी अद्वितीय रेड्डी नरेंद्र रेड्डी ज्योति अभिमन्यु रेड्डी विराट शोर रेड्डी सकुटुम्बानाम् एवं मंडाल गोत्रोद्भवस्य त्रिपुरशेट्टी शेखर सुशीला
मातृश्री सुशीला सकुटुम्बानां श्रीकर सकुटुम्बानामेवं कश्यपसगोत्रोद्भवस्य मामडि राजेश रवलिका रचना ललिता लक्ष्मी सरोजना सकुटुम्बानामेवं श्रवणशिगोत्रोद्भवस्य गाढिदुर्गया लक्ष्मी राजकुमार रम्या मेघश्री हरीश्वर्धनावदेस्य सकुटुम्बानां रामानुजगोत्रोद्भवस्य श्रीधर स्वाति हारिका हन्विका सकुटुम्बानामेवं मधुनागरगोत्रोद्भवस्य भण्डारिबाबुरेड्डी नामधेयस्य सकुटुम्बानामेवं कुडिमलगोत्रोद्भवस्य कोडि रमेश सविता सिन्धुजा शिवा नामधेयस्य सकुटुम्बानां सबन्धवानां क्षेमस्थैर्यवीरभयायुवारोगेश्वरावृद्ध्यर्थं धर्मावृद्धिरामोक्षुदावृद्ध्यर्थं श्री वेंकटेश्वर स्वामी कृपया अनुग्रहस्तु। ओम नमो नमो भगवते जातनागेरसामेत्यग्रे भागं देवेभ्यः वेदाचन्द्रमास्थिरति दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठति। जय श्रीमन्नारायण। वेंकटेश्वर स्वामी अनुग्रह प्रसाद सिद्धिरस्तु, शुभमस्तु।